नमस्कारः। अद्य 15 डिसेम्बर् मासस्य 30 दिनाङ्कः। अहमत्र कोट्टयं जनपदे तिरुवार्प इति स्थाने अस्मि। वार्प इत्युक्ते बृहत् वेसल एव। तिरुवार्प इत्युक्ते भगवतः बृहत् वार्प इति एतस्य स्थानस्य अर्थः। अत्र मीनचिल् इति नदी अस्ति। मीनचिल् नदी समीपे एव तिरुवार्प इति स्थानम्। अत्र एव तिरुवार्प श्रीकृष्णमन्दिरमस्ति। पुरातनमन्दिरं प्रायशः अहं पठितवान् सार्ध 8 शतके AD 850 मध्ये मन्दिरस्य निर्माणं जातमिति। मन्दिरस्य कथा अस्ति, कंसवधस्य अनन्तरं भगवान् श्रीकृष्णस्य बृहती बुभुक्षा अस्ति। अतः अत्र चतुर्बाहु श्रीकृष्णस्य विग्रहमस्ति। अत्र विग्रहस्य अधः वार्प इति उरुळि इति अस्ति एव। अत्र प्रातःकाले इत्युक्ते विश्वे सर्वोत्तमः प्रथम ओपनिङ्ग् मन्दिरम् अस्माकम् एतत् तिरुवार्प मन्दिरमेव। प्रातःकाले सार्धद्विवादने मन्दिरस्य उद्घाटनं भवति। इत्युक्ते द फस्ट् टेम्पल् टु ओपन् इन् द वर्ल्ड् for puja. And the difference in this temple is that before Abhishekam, Bhagavan is very hungry. So his tummy is actually subsided, and there is a small kingini, a small kind of a bell, which is hanging lower, which means the god is eternally hungry here. So he needs to be given food. So the first thing that the pujari does is to prepare the nivedyam and give it to offer it to the Lord to subside his hunger. And the god is perennially, eternally hungry here. That is the bhavam in this temple, which means he is so tired after assassinating Kamsa that he comes here. And there are multiple stories about the idol and how it was found, etc., which is available on social media. But I will not get into details of that. But this is a very holy temple, very famous Krishna temple. And the beauty of this temple is Krishna in his Chaturbahu form. We can just go around the temple and have a look at the temple and its surroundings. So this is the अत्र अश्वती अस्ति मया सह। अत्र अश्वत्या सह मम अनुजः अस्ति हरिगोविन्दः कण्णन्। सः एव अस्माभिः सह आगत्य मन्दिरतीर्थाटनकार्यक्रमे आगतवान्। अत्र मन्दिरस्य ध्वजस्तम्भः अस्ति। अत्र मन्दिरस्य कानिचन दृश्यानि अहं दर्शयामि। मन्दिरस्य मुख्यकार्यालयमस्ति। अत्र मन्दिरं बृहत् मन्दिरमेव, किन्तु अत्र तु सम्यक् एतदेव, अत्र जनसम्मर्दः न्यूनमस्ति। मन्दिरस्य अन्तः स्तम्भे गणपति प्रतिमा अस्ति, गणपति विग्रहः अस्ति। मन्दिरस्य बहिः भूदत्तान् इति भगवतः विग्रहः अस्ति। मन्दिरं तु अहं पूर्वमेव उक्तवान् सार्ध 1,000 पुरातनमस्ति। मन्दिरस्य अन्तः गत्वा छायाचित्रं चलनचित्रं च कर्तुम् अनुमतिः नास्ति। अहम् अतः बहिःतः दर्शयामि तिरुवार्प मन्दिरस्य दृश्यानि। शान्तमेव सुन्दरमेव। इदानीं डिसेम्बर् मासम् अस्ति, अतः केरळमध्ये तावद् उष्णः नास्ति। किन्तु मन्दिरस्य मुख्यकवाडः एतादृशमस्ति। जनाः तु भक्तजनाः न्यूनमेव, अतः सम्यक् रीत्या भगवतः श्रीकोविल् पुरतः स्थित्वा दर्शनं कर्तुं शक्नोमि। ह्यः तु उळनाड् इति मन्दिरं गतवान् अहम्। उळनाड् इत्युक्ते तत्रापि श्रीकृष्णमन्दिरमेव, बालकृष्णमन्दिरमेव। ह्यः अपि बालकृष्णस्य दर्शनम् अभवत्। अद्य तिरुवार्पमध्ये बालकृष्णस्य दर्शनं, चतुर्बाहुबालकृष्णस्य दर्शनमेव। महदी बुभुक्षा अस्ति बालकृष्णस्य अत्र। एतदेव भावम्। तिरुवार्प मन्दिरस्य बहिःतः
कानिचन दृश्यानि अहं दर्शयामि. पश्यतु, एतत् सर्वं पुरातनकेरळीयशैल्यामेव अत्र सर्वं पुरातनगृहाणि. अत्र श्रीकृष्णस्वामिक्षेत्रं तिरुवार्प् इति लिखितमस्ति. तिरुविताङ्कूर् देवस्वं बोर्ड् श्रीकृष्णस्वामिक्षेत्रं तिरुवार्प्. तदनन्तरं मन्दिरस्य मुख्यकवाडस्य दृश्यम्. अत्र लिखितमेव ओं नमो नारायणाय पळ्ळियुणर्तल् द्विवादने इत्युक्ते द्विवादने मन्दिरस्य उद्घाटनं भवति इति. पूजासमयम् अपि तत्र लिखितमेव सार्धद्विवादनः. प्रथमं तु नैवेद्यसमर्पणं भगवतः कृते. तत्रापि हस्ते पूजारी कुञ्चिकाम् उपयुज्य द्वारस्य उद्घाटनं करोति. तत्र यदि पूजारी विलम्बेन आगच्छति चेत् अत्र एकं परशु इत्युक्ते आक्स् इति स्थापितमस्ति. तत्र लिखितमस्ति, यदि पूजारी न आगच्छति, तस्य विलम्बः भवति चेत् भक्ताः एव स्वयमेव स्वीकृत्य परशु उपयुज्य मन्दिरस्य उद्घाटनं, द्वारस्य उद्घाटनं करोतु इति. That means the devotees have been requested that if the pujari comes late for some reason, it has never happened, there is an axe that is kept. I'm not able to take the photograph of the axe. You can use the axe to break open the temple door to ensure that and offer food to the god, because that is the bhavam, because the god is eternally and perennially hungry in this temple is what the legendary story is. मन्दिरस्य अन्तः, मन्दिरस्य समीपे च एतानि लघु मन्दिराणि अस्ति. तिरुवार्प् शिवक्षेत्रं, शिवन् कोविल्. मुख्यमन्दिरमस्ति तिरुवार्प् श्रीकृष्णस्वामिक्षेत्रं. तदनन्तरं देवीक्षेत्रं कोच्चमलं. तत्र अहं न गतवान्, तद् किञ्चित् समीपे अस्ति इति ते उक्तवन्तः. भूतत्तान् इति, तत् मन्दिरस्य प्राङ्गणे एव अस्ति भूतत्तान् इति, तदहं दृष्टवान् एव. अत्र मन्दिरस्य मुख्यविग्रहस्य दृष्टिस्थानं पश्चिमदिशायाम् अस्ति. द डैटी लुक्स् टुवर्ड्स् द वेस्ट् सैड् इन् दिस् टेम्पल्. तदनन्तरं बलियमठम् इति अस्ति. समीपे यक्षि गन्धर्वक्षेत्रम् अस्ति. तदनन्तरं पळ्ळिवेट्टत्तर, यत्र सान्दीपनी महर्षेः उपवेष्टुं स्थानम् इति सङ्कल्पः. तदनन्तरं गणपति सुब्रह्मण्यन् शास्ताव तु मन्दिरस्य अन्तः एव अस्ति. गणपति तु स्तम्भे अस्ति, अहम् उक्तवान्. एतादृशम् अत्र मन्दिरस्य अन्तः एतानि लघु मन्दिराणि, अन्यविग्रहाः च सन्ति इति अत्र लिखितमस्ति. तत् सर्वमहम् अत्र मम दूरवाण्यां चलनचित्ररूपेण स्वीकृतवान्. एवम् उक्तवान् अहम्. अत्र मन्दिरस्य विग्रहस्य एतादृशं चतुर्बाहुः तस्य अस्ति एव. तदनन्तरम् उरुळि इति, वार्प् इति अपि वक्तुं शक्नोमि. एतदेव अत्र विग्रहस्य प्रतिष्ठायाः विशेषता इति अहं वक्तुम् अत्र शक्नोमि.